Hello guys, welcome to Unstoppable Ayurved YouTube channel. मासेर्द्विसङ्ख्ये मागार्ध्यैः क्रमात् षडृतवः स्मृताः शिशिरोऽथ वसन्तश्च ग्रीष्मो वर्षा शरद्दिमाः शिशिराध्यास्त्रिभिस्तेस्तु विद्यादयनमुत्तरम् आदानं च तदा दत्ते नृणां प्रतिदिनं बलम् तस्मिन् ह्यत्यर्थतीक्ष्णोष्णरुक्षा मार्गस्वभावतः आदित्यपवनाः सौम्यान् क्षपयन्ति गुणान् भुवः तिक्तः कषायः कटुको बलिनोऽत्र रसः क्रमात् तस्मादादानमाग्नेयं ऋतवो दक्षिणायनम् वर्षादयो विसर्गश्च यद्बलं विसृजत्ययं सौम्यत्वदत्र सोमो हि बलवान् हीयते रविः मेघवृष्टेऽनिलै शीते शान्ततापे महीतले स्निग्धाश्चेहाम्ललवणमधुरा बलिनो रसाः स्वादुं निदाधे शरदि स्वादुतिक्तकषायकान् शरद्वसन्तयो रुक्षं शीतं घर्मघनान्तयोः अन्नपानं समासेन विपरीतो मतोऽन्यदा नित्यं सर्वरसाभ्यास स्वस्वाधिक्यमृतावृतौ ऋत्वोरन्त्यादिसप्ताहा ऋतुसन्धिरिति स्मृतः तत्र पूर्वो विदित्याज्य सेवनीयो परः क्रमात् असत्म्यजा हि रोगाशु सहसा त्यागशीलनात्